देवी नारायणीयं दशकं 5 जाता सुदेळ मनुसप्तमस्य सम्प्रार्थितोऽनेन मुनिर्वसिष्ठः शम्भो कटाक्षेण सुतां कुमारं चक्रे सकालेन बभूव राजा सुद्युम्ननामा मृगया विहारे गतो गयारूढ इळावृतं सः स्त्रीत्वं पुनः प्राप्य सुतं हिमांशोः वव्रे पतिं पुत्रमसूतजैष निवेदयत् सा गुरवे वसिष्ठाय ऐषा कदाचिन्निजपुंस्त्वकामं तत्साधनार्थं वरमेव दद्यो मुनिप्रसन्नस्तमुवाच शम्भुः इळावृतं मा पुरुषप्रयातो प्रयाति चेत् सोऽस्त्वबला तदैव एवं मया निश्चितमेव सौम्य गौर्या प्रसादाय भवान् प्रियो मे न पक्षभेदोऽत्र ममास्ति गौरी भवांश तृप्तो भवतां मदीयो इतः परार्धस्य मनोरपत्यं मासं पुमान् स्याद् वनिता च मासम् एवं शिवोक्तेन मनोरपत्यं लब्ध्वा च पुंस्त्वं धरणीं शशास स्त्रीत्वे च कर्मेषु निनायकानां जनो न चैनं नृपमभ्यनन्दते पुरूरवस्यात्मसुते अर्पयित्वा राज्यं विरक्तो वनमेत्य भूपः श्रीनारदात् लब्धनवार्णमन्त्रो भक्त्या सदद्यो भवदारिणीं त्वां सिंहादिरूढाम् अरुणाब्जनेत्रां त्वां सुप्रसन्नामपि वीक्ष्य नत्वा स्तुत्वा च भक्त्या स्थिरपुंस्त्वमेष लेभे अथ सायुज्यमवापचान्ते शौर्यं न वीर्यं न च पौरुषं मे नैवास्ति च स्त्री सकजातितीक्ष्या मूढो न जानामि अशुभं शुभं च देयं त्वया मे शुभमेव मातक पश्यानि मातः प्रवरान् गुरुंस्ते कारुण्यतो मां सुपदानयन्तु सत्सङ्गसम्भावितचित्तवृत्तिः भवानि ते देवि नमः प्रसीद नमस्ते जगच्चिन्त्यमानस्वरूपे नमस्ते महायोगिनि ज्ञानरूपे नमस्ते नमस्ते सदानन्दरूपे नमस्ते जगद्धारिणि त्राहि दुर्गे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।